सर्वदिव्यमंगल विग्रहाय श्रीमते नारायणाय नमः। आर्घ्यं समर्पयामि, नीरु भाग्यं समर्पयामि, नीरु आचमनीయం సమర్పయామి। నీరు తోపాలి। ప్రసాదంపై నీటిని చల్లి తులసి దళం నుంచి సురభి ముద్రను చూసి మృగముద్రతో నివేదన చేయాలి। नित्यमंगलम कर्कटे पूर्व पल्गुन्या तुलसी कानोद्भवा पाण्ये विश्वम्भरं गोदा वन्दे श्रीरङ्गनायिके कर्कटे पूर्व पल्गुन्या तुलसी कानोद्भवा कालभैरवं भजे सोरटङ्गपुरारिनाथ कालभैरवं भजे सोरटङ्गपासदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम् विक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनाथ कालभैरवं भजे काशिकापुरादिनाथ काशिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं शिवं समस्तलोकविग्रहं निर्मलं मनोजहेमकिङ्कणीनसद्गतिं काशिकाभक्तिविरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं प्रणमामि सदा शिवलिङ्गम् अष्टदलो परिवेष्टितलिङ्गं सर्वसमुद्रविष्णुपूर्णचन्द्रनिवारणं विलसत्कुण्डलतरुदेवं कृष्णं वन्दे जगद्गुरुं मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं विश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्साङ्गं महोरस्कं वनमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं देवकी